ସକାଳୁ ଟିକେ ଦକ୍ଷିଣ ଦ୍ୱାର ପଶ୍ଚିମ ଦ୍ୱାରକୁ କୁହନ୍ତୁ ମହାପାତ୍ର। ଯେତେବେଳେ ପର୍ଯ୍ୟନ୍ତ ଆପଣଙ୍କୁ ଆଦେଶ ନ ମିଳିଛି ଏସି ସାହେବ କିମ୍ବା କଣ୍ଟ୍ରୋଲ ରୁମ୍ରୁ, ସେ ପର୍ଯ୍ୟନ୍ତ ଆପଣ ଛାଡ଼ି ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ତମେ ମର୍ଦ୍ଦରେ ତମେ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। अतः पञ्चदशोऽध्याय श्रीभगवानुवाच। हृदमूलमर्धसाकामस्य तत्प्रारुराव्ययं छन्दांसि यस्य पर्णानि जस्तभेद सवेदवित् अदुर्चादुपसुता तस्य शाखा गुणा प्रवृदा विषया प्रवाणा अधश्च मूलानि नुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमसह्य तथोपलभ्यते न चार्दिन च सम्प्रतिष्ठा अस्य तथमेन सुविरूढमूलमसङ्गशस्त्रेण दृढेन छित्त्वा तत्पथः तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ते भूयः। त्वमेव चाद्य पुरुषः प्रपद्ये यथा प्रभृति वसुता पुराणि निर्माणमोहजितसङ्गदोषाध्यत्मं नित्याविनिरोधकामः द्वन्द्वैर्विमुक्ते सुखदुःखसङ्गे गच्छन्त गूढापदमं वयं तत् न तत् भासयते सूर्य न शशाङ्क न पावक यद् गत्वा न निवर्तन्ते तद्धामं परमं मम। त्वमेवांश जीवलोके जीवभूता सनातनः मनसष्टानेन्द्रियाणि प्रकृतिंस्थानि कर्षति शरीरं च वाप्नोति यच्छाभिक्रमातीश्वर गृहीतैतानि संयान्ति वायुर्गन्धानि वासयात् श्रोतं चक्षुप्रसनं च रसनं घ्राणमेव च यदादित्यं गतं तेजं जगत् वासयतेऽखिलं छिद्रमसि यदा तद्दाजो विद्धि मामकां गमाविश्य च भूतानि धारयाम्यामोजसा पुष्पाणि। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। परमात्मा किलाहृतं लोकत्रयमाविश्यं विवर्तव्या ईश्वर यस्मादक्षरमतोऽपि क्षरदापि चोत्तमः अतस्मिन् लोके च वेदेश्च प्रथितः पुरुषोत्तमः यमामेव सम्मूढो जानाति पुरुषोत्तमः सर्वं विभजन्ति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ।